व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकृश्रे पुण्डरीके निषण्यः अम्लानश्रीरमृतविषदैरंस्वेप्लावयन्माम् आविर्भूयाद्धनघमहिमा मानसे वागदीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इत्यामक पटले सम्बद्धा समीप विद्वांसः समेपि जिज्ञासवा छात्रा सहृदय सज्जना एतस्य संस्कृत शौर्यम् आमुख पठनस्य संस्थापक प्रबंधकस्य डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने एतस्यैव सूत्रस्य व्याख्यानावसरे तत्र पक्षद्वयं स्थापितं यत् अत्र किं पुनः शब्दतः साम्ये सांख्यातानुदेशो भवति अहुषित अर्थतः इति पक्षद्वयम् संख्यातानुदेश विषये कथितम्। तत्र शब्दतः संख्यातानुदेश भवति इति पक्षमादाय विचारः संजातः, अनन्तरम् अर्थतः अपि संख्यातानुदेश विषये विचारः अभवत्। अत्र अर्थतः संख्यानुदेशः स्वीकरणीयः इति पक्षे एकः तर्कः दत्तः, द्वितीयोपि तस्य दूषण विषये तर्कः दीयते। आत्मनेपदनिष्ठा सार्वधातुक द्विग्रहणेषु आत्मने पद विधि निष्ठा सार्वधातुक द्विग्रहणेषु दोषो भवति, अर्थात आत्मनेपद विधाने आत्मनेपद विधि विषये निष्ठा विषये सार्वधातुक द्विग्रहणेषु आत्मने अत्र दोषः भवति। अर्थतः यदा संख्यातुनेति संख्यातानुदेशः क्रियते कथम् आत्मनेपदभिश्च न सिद्ध्यति अनुदात्तगित आत्मनेपदम् अनुदात्तगितौ द्वौ आत्मनेपदमित्यस्य द्वौ अर्थौ तत्र संख्यातानुदेशः प्राप्नोति। अनुदात्तगित आत्मनेपदम् अत्र अनुदात्त इति ङित् इति धातुः यः वर्तते तस्मात् आत्मनेपदस्य विधानं भवति, किन्तु आत्मनेपदेनैव द्वयोः ग्रहणं भवति, तङ्गानाम् आत्मनेपदं तङ् इत्यस्य ग्रहणं भवति, आनौ इत्यस्य ग्रहणं भवति, शानस्कानस् इत्येन अन्यानौ। तेन यः अनुदात्तः वर्तते धातुः तस्मात् तङ् प्राप्नोति, यश्च ङित् वर्तते तस्मात् आनौ भवतः इति अयं दोषः अत्र भवति। एवं रदाभ्यां निष्ठातोनः पूर्वस्य च दः, अत्रापि निमित्तत्वेन रेफदकारौ इति द्वौ निष्ठा इति पदेनापि द्वयोः ग्रहणं भवति, त इत्यस्य तवत् इत्यस्य, तेन रेफात् परः यक्ता तकारः तस्य नत्वं स्यात्, दकारात् परः यक्तवत् तकारः तस्य नत्वं स्यात् संख्यातानुदेशेषु इति अयं दोषः। इष्यते तु उभयोः स्यात्, अन्यथा भिन्नम् इति रूपं स्यात्, तत्र भिन्नवान् इति रूपं स्यात्, भिन्नः इति भिन्नम् इति रूपं न स्यात्, छिन्नवान् इति रूपं स्यात्, छिन्नम् इति रूपं न स्यात्।
इत्थम अयम दोष अपतत सर्वधातु द्विग्रहणेन चापि दोषो भवति श्नसोर लोपः श्नम अस्ति इदु श्नम एवं अस् धातु इति द्वौ धातु भवतः द्वौ तत्र अश्नम इति प्रत्ययः अस् इति धातु द्वौ भवतः श्नसोर लोपः अनयोः हकारस्य लोपः भवति सार्धातुकम् इत्यस्य श्नसोरलोपः तत् सार्धातुकम् इत्यस्य अनुवृत्तिः भवति तो सार्वधातुकम् इत्यस्यापि द्वौ अर्थौ भवतः तिङ्क्षित् सार्वधातुकम् तिङ्गपि सार्वधातुकम् शप् अपि सार्वधातुकम् तर्हि अश्नसः यदा तिङ् विषयः भवति तदा तु लोपः भवति निराशित विषय वो तदा न भविष्य असधातो अकारस्त तय लोप सैत् यदा शित प्रत्यय सैत् अन्यथा तिंग प्रत्यय न भवे एवं अत्रापि दोषः एतस्मिन् विषये कैयटः किंचित् विचारयेत् ननु आत्मे पद संज्ञा न तंग शब्दस्य किंतु तत्प्रत्यायितानां नवानां तदानीं इति नास्ति अर्थतः साम्यं नैष दोषः तद्रूपापन्नास्तादेः आत्मपदशब्देन प्रत्यायन्ति इत्यस्मिन् साम्यम् अर्थात् यद्यपि तादयः न वर्तते यथा यथासङ्ख्यं न भवति किन्तु आत्मपदेनैव ते सर्वे प्रत्यायन्ति इति कृत्वा आत्मपद इत्यनेन तङां ग्रहणम् अभवत् आनु इति ग्रहणं भवति यत् संख्यातम् उद्देशः भवति महाराज सार्धातुक द्विग्रहणेषु इत्यस्य किं तात्पर्यम् एतस्य व्याख्यानं वदति कैयटः द्वौ गृह्येते येषु तानि द्विग्रहणानि सार्वधातुकस्य द्विग्रहणानि इति सार्वधातुक द्विग्रहणानि अतः यत्र द्वयोः ग्रहणं भवति अत्र सार्वधातुक द्विग्रहणानि द्विग्रहणेषु इति अत्र कर्मार्थिके प्रयोगः वर्तते सार्धातु ग्रहणेषु दोषो भवति तो सार्धातुमपि तेषु गृह्यते तेन विशेष्यन् इत्यर्थः अर्थात् सार्धातु संज्ञकस्य संज्ञकयोः उभयोः तिङ् इत्यस्य शित् इत्यस्य च ग्रहणं भवति एवमेव अन्यत्रापि दोषः एङ्गः पूर्वत्वे प्रतिषेधो वक्तव्यः एङ्गः पूर्वत्वे प्रतिषेधो वक्तव्यः अर्थतः पक्ष एङ्गः पदान्तादति घसिङ्घशोश्च घसिङ्घशौ इति द्वौ एङ् इति द्वौ अर्थ एङ्गः पदान्तादति इत्यस्य अनन्तरं घसिङ्घशोश्च इति सूत्रं वर्तते सः तत्र एङ्गः परयोः घसिङ्घशोः पूर्वपरयोः पूर्वरूपे एकादेशः भवति अर्थः भवति तेन हरेः विष्णोः इत्यनयोः सिद्धिर्भवति किन्तु अत्र किं स्यात् घसि परे तत्र घसि परे पूर्वरूपः तत्र ए इत्यस्य पूर्वरूपः स्यात् घस् परे औ इत्यस्य ओ इत्यस्य पूर्वरूपः स्यात् सर्वत्र न पूर्वरूपस्य अनयो एवमत्र दोषः एते त्रयः दोषाः त्रिभिः वार्तिकैः दत्ताः सन्ति एतेषां यदा समाधानं स्यात् तदैव अर्थतः संख्यातानुदेशः गृहीतो भवेत् इति समस्या सञ्जाता अत्र भाष्यकारः किं वदति भाष्यकारः कथयति अस्तु तर्हि शब्दतः यतोहि शब्दतः संख्यातु न संख्यातानुदेश स्वीकारे एकः एव दोषः एकेन वार्तिकेन दत्तः वर्तते अत्र त्रिभिः वार्तिकैः अनेके दोषाः समुपस्थापिताः इति कृत्वा तत्र शब्दतः एव संख्यातानुदेशः गृह्णीयः
शब्दतः सामे संख्याता उदेशक है। तत्र स्मारयति तम दोषम यह दोष पूर्व दत्ता सी ननु चोक्तम संख्या साम्यम शब्दतश्चेत् रलादयः परस्मैपदानां डारौरसः प्रथमस्य अयवा याव एच इत्य अनिर्देशस्य इति दोषः दत्तस्य संख्या साम्यस्तस्येत् रलादयः परस्मैपदानां अत्र परस्मैपद ग्राह्याः अनेके सन्ति अंतरत प्रस्मैपदत्वेन तत्र एकस्य ग्रहणं तत्र णलादयो बहवः परस्मैपदानमित्येकः अतः शब्दः वैषम्या संख्यात्मानुदेशान भवति डारौरसः प्रथमस्य डारौरसः बहवः प्रथमस्य इत्येकः शब्दः वैषम्या संख्यात्मानुदेशान भवति एवं येचो यवा यावः अत्र अयवा याव बहवः एच इत्येक वैषम्य संख्यात्मदेशन प्राप्त एवं रूपेण ये दोषा दत्ता तेषां समाधानं कथं स्यात् भाष्यकारेण कथ्यते एते ये दोषा दत्ता ते सर्वे एतस्य यथासंख्यमनुदेशानां सूत्रस्य उदाहरणानि एव न सन्ति अत्र तत्र न दोषः कथम् एते उदाहरणानि भवन्ति एतानि उदाहरणानि न भवन्ति तत्र कथम् इत्थम् उच्यते यतो हि तत्र स्थाने दर्तमा इत्यनेनैव सिद्धिर्भवति कथम् अनेन व्यवस्था भविष्यति अत्र सादृश्यं कथं गृह्येत उच्यते एकार्थस्य एकार्थः द्व्यर्थस्य द्व्यर्थः बहुवर्थस्य बहुवर्थः परस्मैपदार्थस्य सरलमः इत्यत्र परस्मैपदग्राह्याः नौ तर्हि प्रथम पुरुष द्वितीय मध्यम पुरुष उत्तम पुरुष तत्र तिक्त जी इत्यत्र सर्वत्र यह एकत्वार्थकः एकत्वार्थस्य प्रथमस्य द्वर्थस्य स्थाने तत्र द्वितीय द्विवचनस्य बहुवर्थस्य स्थाने बहुवचनस्य एव रूपेण तत्र समेषां विधानं भवति मरणे एवमेव तत्र एचु एव इति विषये अपि दत्तं वर्तते तत्र संवृतावर्णः विवृतावर्णस्य विवृतावर्णः अत्र संवृतावर्णः कः विवृतावर्णः कः ए ओ इत्यत्र यतो हि ए ओ ऐ औ एतानि सन्ध्यक्षराणि भाष्यकारेण अपि स्वीकृतानि वर्तन्ते तत्र अ ए ओ इत्यत्र अकारः एकमात्रिकः संवृतः अर्धमात्रिकः संवृतः वर्तते अयौ इत्यत्र तु सार्धमात्रिकः सः विवृतः वर्तते इति सिद्धान्तितम् एतस्मिन् तत्र अनयोः सूत्रयोः भाष्ये फलतः अत्र संवृतावर्णस्य संवृतावर्णः अर्थात् एकारस्य स्थाने ऐ इति आदेशः ओकारस्य स्थानेऽपि ओकार इति आदेशः ऐकारस्य स्थाने तत्र आय इति आदेशः औ इति स्थाने आव इति आदेशः भवति अत्र एकारः यः वर्तते तत्र अकारः संवृतः तत्सवर्णी अत्र भवति अय इति ओ इत्यत्र इत्यत्रापि ओ इति संवृतः तत्र तस्य स्थानित्वा तत्र संवृतावर्णः भवति एवम् ऐ इत्यत्र विवृतावर्णः विवृतावर्णस्य स्थाने अत्र विवृतावर्णः अत्र ऐ भवति एवम् औ स्थानेऽपि आव इति आदेशः वर्तते एवं विचारः जायते एतस्मिन् विषये कैयटः किञ्चित् वक्ति किं वक्ति यद्यपि शास्त्रे अकारस्य विवृतोपदेशः कृतः तथापि लौकिकप्रयोगापेक्षया एतत् उक्तम् अर्थात् ए ओ इत्यत्र ऐ औ इत्यत्र यः अकारः सर्वोऽपि अकारः विवृतः
निरुतोपदेश तस्य वर्तते। किंतु प्रयोगे संवृतम भवत, तो लौकिक प्रयोगापेक्षया अब संवृतावरण संवृतावरण विवृतावरण से विवृतावरण यदि भाष्यकारेण उक्तम समाहित। नागेशा इत्यस्मिन् विषये किंचित् भिन्नं वक्ति तस्य समाधानम् अपि ददाति, मतांतरं प्रस्तौति। केचित् तु ए ओ इत्यनयो संवृतावरणत्वे मानाभावः ह्रस्वाकारौ व्यतिरिक्तानां व्यतिरिक्ताचां विवृतत्वस्यैव अग्निसूत्रे भाष्योक्तत्वात् प्रत्यापत्ति शास्त्रावयवे प्रवृत्तौ मानाभावच्च। केचित् पदेन कथयति एव इत्यनयो यः अवर्णः सः संवृतः इत्यत्र न किञ्चित् कश्चन तत्र प्रमाणविशेषः। ह्रस्वा प्रत्यापत्ति शास्त्रावयवे प्रवृत्तौ मानाभावच्च, तत्र लौकिक प्रयोगे प्रसिद्धत्वस्य कस्यचित् प्रत्यापत्ति शास्त्रावयवे प्रवृत्तौ तत्र न किमपि प्रमाणम्, शास्त्रदृष्ट्या तस्य असिद्धत्वात्। यतो हि यः संवृतः भवति, संवृतः अकारः स अ इति सूत्रेण भवति, यस्य कस्यचित् सूत्रस्य प्रवृत्ति भवति तद्दृष्ट्या तत्सूत्रम् असिद्धं जायते, अतः तत्र विवृतो विवृतम् एव विवृतः एव अकारः तिष्ठति इति शास्त्रदृष्ट्या तस्य सिद्धत्वात् चिन्त्यमिदम् इत्याहु इत्यनेन परस्य विचारम् अत्र प्रस्तुतवान् नागेशभट्टः। स च स्वयमेव समादधाति अन्ये तु इत्यादिना, अन्ये तु एतद्भासप्रामाण्यात् ए ओ इत्यनयोः अकारांशे संवृतत्वम् इतरांशे एव विवृतत्वम्। अत्र एकारे ओकारे यः अकारः सः संवृतः, ऐकारे औकारे च विवृतः इत्येव भाष्यप्रमाणः स्वीकरणीयः। तदुपरागाच्च न संवृतस्य लोके प्रयोगे स्पष्टम् अवभासः, किन्तु तत्र इ इत्यस्य सत्त्वात् इ इत्यस्य उपरागवशात् तत्र विवृतत्वमेव दृश्यते, संवृतत्वं न दृश्यते इत्येव अत्र तदुपरागवशाच्च संवृतत्वस्य लोके प्रयोगो स्पष्टमभासः। अयौ इत्येवस्तु अकारांशे विवृतत्वम् इत्याहु अनेरूपेण अत्र विवृतत्वं स्वीकरोति। एवं दोषदानविषये अपरमपि एकं वार्तिकं वार्तिकारः प्रस्तौति, अतिप्रसङ्गो गुणप्रतिषेधे किञ्चित् शब्दतः चेत् संख्यात्वानुदेशः तत्र शब्दतः साम्य संख्यात्वानुदेशः गृह्यते। अत्र गुणवृद्धिप्रतिषेधे तत्र दोषः भवति, अतिप्रसङ्गः भवति। कथं गुणप्रतिषेधे किङ्गिति गुणवृद्धि द्वे तत्र किङ्गितौ द्वौ तत्र संख्यातानुदेशः प्राप्नोति, अर्थात् गीत परे एव गुणस्य प्रतिषेधः, कित परे वृद्धेः प्रतिषेधः, किङ्गितोः उभयोः परयोः तत्र गुणवृद्धि प्रतिषेधः न स्यात् संख्यातानुदेशे स्वीकारे। भाष्यकारः वदति नैष दोषः, अत्र दोषः नास्ति। कथं गकारोऽप्यत्र निर्दिश्यते, अत्र गकारो किङ्गिति, अत एव तत्र किङ्गिति च सूत्रस्य वृत्तौ गित् किन् गित् गिन् निमित्ते गुणवृद्धौ गुणवृद्धिः नास्ति, कितकिनिमित्तौ गुणवृद्धौ नास्ति। अत्र कित् ङित् ङित् तत्र त्रयः तत्र निमित्तविशेषः अत्र दत्ताः सन्ति। एवं नैष दोषा गकारोऽप्यत्र निर्दिश्यते, अत्र प्रश्नः भवति
गकार चेत निर्दिष्ट तरी सूत्र श्रवण सैन श्रवण तो नवती सूत्र अत्र गकार प्रश्लिष्ट वर्त है अत्र किं मानो कथम न दृश्य से चेत वर्त है अथवा तद्गकार ग्रहण पृथक्तया सूत्रे करणीय वा उच्यते न करणीय न कर्तव्य क्रियते न्यासे तत्र तथा न्यासा क्रियते गकार सूत्र न्यासा क्रियते ककारे गकारः चर्तभूतः निर्दिश्यते तत्र ककारद्वयम् एकः ककारः ककारस्य बोधकः अपरः गकारस्य बोधकः यतो हि ककारे परे गकारस्य तत्र गकारस्य स्थाने तत्र ककारः भवति खरिचन्ति सूत्र तो प्रथमः गकारः अनन्तरं ककारः अनन्तरं ङकारः ङिति इत्येव सूत्रस्य स्वरूपं जायते अपरत्र दोषः उदिकूले रुजि बहोः अत्र दोषः भवति उदिकूले उदिकूले द्वे रुजि बहौ द्वौ तत्र संख्यातानुदेश प्राप्नोति शब्दतः चेत् स्वीक्रियते साम्यं संख्यातानुदेश विषये अत्रापि प्राप्नोति यतो हि उदि इति कूले उदि च कूलं च इति उदिकूले रुजि बहोः रुजिश्च वश्च इति रुजि बहौ तयोः रुजि बहौ अत्र रुजि बहौ द्वौ तत्र संख्यातानुदेशः प्राप्नोति भाष्यकारः प्रतिपादयति यत्र तु न दोषः कथम् अत्र उदिः इति उपपदं नास्ति उदि इति विशेषण वर्तते कस्य विशेषण वर्तते रुज धातो वह धातो अर्थात उत पूर्वक या रुज धातु उत पूर्वक या वह धातु तत्र यदा कूल शब्दः उपपदत्वेन उपपदः भवति तदा उत पूर्वभ्याम उत पूर्वाभ्याम रजिभाभ्याम कूले उपपदे तत्कार्यं भवति अत्र प्रदीपकारः व्याख्याति उद इति पञ्चम्यः स्थाने सप्तमी अत्र उदि इति सप्तमी किन्तु सप्तम्यः अर्थः तस्य नास्ति अपि तु पञ्चम्यः अर्थः वर्तते पञ्चम्यः स्थाने तत्र सप्तमी वर्तते व्यत्ययोर्बहुलं व्यत्ययोर्बहुलम् इति सूत्रेण अत्र विभक्तेः व्यत्ययः वर्तते अतः उतः परयोः उदः परयोः रुजिबहोः कूलोपपदयोः अत्र कार्यं भवति इति वर्तते उदः पराभ्यां रुजिबहोः इति एतत् स्वरूपं वर्तते नागेशभट्टः अत्रापि कथयति रुजिबहोः इत्यत्रापि षष्ठी नास्ति अत्र पञ्चम्यः स्थाने षष्ठी वर्तते अत्र षष्ठी तु अस्ति किन्तु पञ्चम्यः स्थाने वर्तते अतः कूलोपपदयोः कूलोपपदाभ्याम् उत्पराभ्याम् रुज् वड्भ्याम् धातुभ्याम् तत्र सः प्रत्ययविशेषः प्रवर्तते एवम् एतस्य समाधानं तत्र भवति अग्रे दोषः दीयते तच्छीलादिषु धातुत्रिग्रहणेषु तच्छीलादिषु धातुत्रिग्रहणेषु दोषः भवति विधि भिदि छिदेः कुरच् विधि भिदि छिदयः त्रयः धातुः वर्तन्ते तच्छीलादि अर्थः अपि त्रयः तच्छील तत्साध तत्कारिषु अत्र तच्छील तत्कर्म तत्कारिषु एवं रूपेण त्रयः अर्थाः त्रयः धातवः एवम् अत्र तच्छील तद्धर्म तत्कारिषु एवं रूपं वर्तते तच्छील तद्धर्म तत्कारिषु
तो तच्छीलार्थे केवलं विदधातो तद्धर्म इत्यत्र विदधातुः तत्कार्येषु इत्यत्र छिदधातो एवं रूपेण तत्र संख्यातानुदेशे व्यवस्थस्य अयमेव दोषः इष्यते तु सर्वे सर्वेषु अर्थेषु तच्छीलादिषु तत्र कुरच् प्रत्ययः स्यात् इति अयम् दोषः अत्र प्रवर्तते एवं घय प्रत्यादि विधाने भी दोष घयादिषु द्विग्रहणेषु दोषो भवति निरभ्योः कुल्लोः अत्र निरभि इति द्वौ अर्थात् निरित उपसर्ग अभि इति उपसर्ग कुल्लौ द्वौ कुधातुः लू धातुः अत्र द्वौ धातु भवतः अत्रापि किं स्यात् निरपूर्वात् कुधातोः प्रत्यय सैत् लू धातु अभिपूर्वका लू धातु प्रत्यय सैत्ते तो निरपूर्वका अभिपूर्वका ऊ धातु निरपूर्वका अभिपूर्वका लू धातु एवं रूपेण स्वीक्रिय अतः दोष भाष्यकार वदति एतस्य आक्षेप से समाधान वदति नैष दोष इष्यते चात्र संख्यातानुदेश निष्पाव अभिलाव अर्थात अत्र संख्यातानुदेश स्वीक्रियते एव यतो हि तादृश निष्पाव एव प्रयोगा भवति तत्र निर्लाव इति प्रयोगः न दृश्यते एवमेव अभिपाव इति प्रयोगः न दृश्यते अभिलाव एव प्रयोगः दृश्यते अत्र अतः अत्र संख्यानुदेश तत्र सिद्धांत सम्मत ये वर्तते अतः तत्र दोष एवं तरी अकर्तरि च कारके भावे चेति द्वौ कुल्लौ द्वौ कुल्लौ द्वौ तत्र संख्यानुदेश प्राप्नोति तो अकर्तरि च कारके संज्ञायां भावे च इति सूत्रत्वे अत्र धातु अपि द्वौ वर्तेते कुल्लौ इति तरी अत्रापि संख्यातानुदेश स्यात् तर्हि किं स्यात् अकर्तरि च कारके पू धातोः घञ् प्रत्ययः स्यात् भावे लू धातोः घञ् प्रत्ययः स्यात् एवम् अत्र स्थितिः भवति अतः अत्र दोषः अवे तिस्रोः करणाधिकरणयोश्च अत्र त्रिधातु श्रीधातु अत्र द्वौ धातु वर्तेते अर्थापि अर्थोपि अर्थौ अपि द्वौ करणम् अधिकरणम् अत्रापि तथैव स्थितिः स्यात् अत्र त्रिधातोः करणे अर्थे घञ् प्रत्ययः स्यात् श्रीधातोः अधिकरणे अर्थे घञ् प्रत्ययः स्यात् इष्यते तु तत्र उभयोः धात्वोः करणे अधिकरणे च प्रत्ययः स्युः अतः अत्रापि दोषः कर्तिकर्मणोश्च भूक्रियो इति तत्र प्रवृत्ति अत्र कर्तिकर्म इति द्वे भूक्रियौ इति द्वौ अत्रापि संख्यातानुदेशः स्यात् एवमेव अत्र किञ्चित् प्रदीपकारः उद्योतकारः उभौ अपि विचारयतः भवतेः अकर्मकत्वात् कर्तैव उत्पदम् करोतेस्तु पदद्वये खलु इष्यते अत्र प्रतिपादयति अत्र कर्तिकर्मणे द्वे भूक्रियौ द्वौ तत्र संख्यातानुदेशः प्राप्नोति एतस्मिन् विषये प्रदीपकारः वदति यत् भूधातुः अकर्मकः तत्र कर्मणि लकारः तत्र कर्मणि तत्र कार्य भूधातुः एव न भूधातुः न भवितुमर्हति अतः भूधातोः तु कर्तर्येव कर्तैव उत्पदं वर्तते करुतोस् भवते अकर्मकत्वात् कर्तैव उत्पदं कर्मविषये अतः अत्र दोषः भवते अकर्मकत्वात् कर्तैव उत्पदम् करोतेषु
उपदद्वये खलिष्यते। क्रीधातो तत्र उपदद्वये भूपदे क्रीपदे उभयत्र तत्र खल प्रत्यय भवति। अन्ये तु प्राप्तार्थस्य भवते उपदद्वये प्रत्ययम् इच्छन्ति। अन्ये तु अर्थात् कश्चित् अन्यस्य मतं वर्तते तत् प्राप्त्यर्थे अयं भूधातुः सकर्मकः भवति, तदा कर्तरि अपि भवति कर्मणि अपि भवति इति तात्पर्यम्। अत्र नागेशभट्टः अन्ये तु इत्यस्मिन् विषये कथयति प्राप्त्यर्थस्य कुत्र तत्र विचारः। ऋतदारतयाति कोपनः शरणं किं रघुपुङ्गवो भवेत् इति रावण मा कृथा मतिं सकिलेशा शरणं भवो विभु। अत्र तर्किता शरणाताकः सुखेन शरणत्वेन प्राप्य इत्यर्थकम् उपपन्नं भवति। अतः शरणं भवो विभु, शरणं भवो विभु इत्यत्र तार्किक शरणाता शरणताकः सुखेन शरणत्वेन प्राप्य, एवं रूपेण तत्र प्राप्त्यार्थे कार्यं भवति इति उदाहरणम् अन्यत् इत्यस्य नागेशभट्टेन दत्तम्। अग्रे अपि दोषविषये तत्र वार्तिकं वर्तते। अनवक्लिप्त्यमर्षयो रकिं वृत्तेऽपि, अनवकृत्यमर्षयो रकिं वृत्ते, अनवक्लिप्त्यमर्षौ द्वौ, अनवक्लिप्ति अमर्ष इति द्वौ अर्थौ, किं वृत्त अकिं वृत्त इति द्वे। अत्र यतो हि अनवक्लिप्त्यमर्षयो रकिं वृत्तेऽपि, अत्र अपि न किं वृत्ते इत्यस्यापि ग्रहणं भवति, तेन किं वृत्त अकिं वृत्त इति अर्थद्वयम्, अनवक्लिप्ति अमर्षौ इति द्वौ। फलतः अत्रापि संख्यातानुदेशः प्राप्नुयात्, फलतः अत्रापि दोषः। एवं क्रिभोक्त्वाडवलौ, क्रिभुधातोः भूधातोः त्वा प्रत्ययस्य रवल प्रत्ययस्य च कथनं वर्तते, अत्रापि संख्यानुदेशः स्यात्। क्रिधातोः त्वा प्रत्ययः भूधातोः रमुल प्रत्ययः इष्यते तु द्वाभ्यामपि द्वयोः प्रवृत्तिः स्यात्, अत्रापि तत्र दोषः। एवम् अधीयान विदुषोच्छन्दो ब्राह्मणानि, अत्रापि दोषः। छन्दः इति भिन्नं, ब्राह्मणम् इति भिन्नं, छन्दो ब्राह्मणानि इति द्वे, अधीते वेत्ते इति द्वे, तदधीते तद्वेद इत्यर्थे भवति तत्र छन्दोधी, छन्दोधीते ब्राह्मणाधीते, छन्दो वेति ब्राह्मणं वेति, ब्राह्मणि ग्रन्थविशेषः तथा शतपद ब्राह्मणं तत्र। अत्र छन्दः इति पदेन यद् ब्राह्मणानापि ग्रहणं भवति, किन्तु उभयो कथनात् छन्दशब्दः मन्त्रभागात्मकः, अतः अत्र छन्दोधीति इत्यर्थः मन्त्रो मन्त्रमधीते, ब्राह्मणमधीते, ब्राह्मणं वेत्ति छन्दः वेत्ति। एवं रूपेण अत्र संख्यातानुदेशः स्यात् अत्र, यतोहि छन्दः शब्द छन्दोधीते छन्दो वेत्ति छन्दोधीते इत्यर्थे छन्दः शब्दात् ब्राह्मणमधी ब्राह्मणं वेत्ति इत्यर्थे तत्र ब्राह्मणशब्दात् अत्र प्रत्ययविधानं स्यात्। एवम् अत्र विचारः। एतस्मिन् विषये नागेशभट्टः अत्र विचारयति छन्दो ब्राह्मणान् यथा अस्माभिः पूर्वमुक्तं छन्दः पदेन तत्र उभयोः ग्रहणं भवति। मन्त्रब्राह्मणयोर्नाम वेदनामधेयम् इति कथनं वर्तते समेषामपि पारम्परिकानां विदुषाम्। अत्र कथं तत्र छन्दः पदस्य ग्रहणम् अत्र वर्तते, मन्त्रपदस्य ग्रहणं करणीयं स्यात्,
मंत्र ब्राह्मणानी अत्र तरी छंदो ब्राह्मणानी कथनम कथम वर्तते यथा समाभि पूर्व उत्तम अत्र छंदः शब्दः ब्राह्मण पदेन सह प्रयुक्तः मंत्र मात्रस्य वाचकः यथा पूर्व समाभि उत्तम तथैव अत्र प्रतिपादयति नागेश तत्र प्रदीपकारः गोवलीवरद न्यायेन छंदः शब्देन मंत्राणां ग्रहणम् यथा गा सर्वे गावः आगतः बलिवर्दोऽपि आगतः यदि गौ इति पदेनैव समेषामपि तत्र गवां ग्रहणं भवति पुनः बलिवर्दस्य कथनस्य कः आवश्यकः यदा छन्दः इति पदेनैव ब्राह्मणस्यापि मन्त्रस्यापि उभयोर्ग्रहणं स्यात् पुनः अत्र ब्राह्मणग्रहणं किमर्थम् अतः अत्र ब्राह्मणग्रहणस्य ब्राह्मणशब्दस्य ग्रहणात् अत्र छन्दशब्दः मन्त्रात्मकः इति बोध्यते दुष्टार्पिते तच्छन्दसि इति ब्राह्मणानां ग्रहणं नित्यं मंत्र इति मंत्रग्रहणं छन्दोग्रहणेन इति ब्राह्मणानां ग्रहणे सिद्धे ब्राह्मण विशेष प्रतिपत्त्यर्थं पुनः ब्राह्मणग्रहणं कृतं तेन याज्ञवल्क्यानि ब्राह्मणानि इत्यत् विषयता न संभवति एवं रूपेण अत्र विचारः अर्थात् गोलीबलिवर्धनेन एवं गो एवं ब्राह्मण वसिष्ठ न्यायस्यापि तथैव ग्रहणं सर्वे ब्राह्मण आगता वसिष्ठोपि आयात यदि ब्राह्मणत्वेनैव वसिष्ठस्यापि ग्रहणं भवति तथा वसिष्ठस्य ग्रहणस् तत्र पृथक्तया यथा कल्पनं वर्तते तथैव छन्दो ब्राह्मणानीति कथनेन यत् छन्दःपदेन ब्राह्मणस्यापि ग्रहणं भवतु वर्तते पुनः यत् तत्र ब्राह्मणपदस्य ग्रहणं वर्तते तेन छन्दशब्दः मन्त्रात्मकः भवति इति तात्पर्यम् अत्र किञ्चित् भिन्नं प्रतिपादयति नागेशभट्टः सः कथयति वस्तुतः गायत्र्यादि छन्दोबद्धेषु मन्त्रेष्वेव छन्दस्त्वम् इति बोधयितुं तत्र ब्राह्मणग्रहणं यतो हि छन्दशब्देन यद्यपि समेषामपि वेदानां ग्रहणं भवितुमर्हति इति निश्चप्रथम किंतु छन्दः शब्दस्य विशेषतया प्रयोगात् इति वक्तुं शक्यते यद् गायत्र्यादि छन्दो बद्धाः ये मन्त्राः तेषामेव अत्र छन्दः पदेन ग्रहणं भवति तत्रैव तत्र छन्दस्त्वम् इति बोधयितुम् अत्र पृथक्तया ब्राह्मणग्रहणं वर्तते जुष्टार्पिते छन्दस्त्यत्र छन्दः पदस्य ब्राह्मणे लक्षणा भवति इति बोध्यते याज्ञवल्क्यानित्यर्थः याज्ञवल्क्यादिभ्यः प्रतिषेधः इति वचनमेव तत्र कृतं वाक्यम् इति एवं रूपेण तथा व्याख्यानं वर्तते अग्रेपि तत्र दोषः भवति रोपधेतोः पथिदूतयोः रोपधेतोः प्राचां तद्गच्छति पथिदूतयोः रोपधेतौ द्वौ पथिदूतौ द्वौ तत्संख्यातानुदेशः तो रोपधेतोः प्राचाम इति सूत्रम् रोपधेतोः प्राचाम इति सूत्रे रोपध इत्यस्य इति इत्यस्य च ग्रहणम् अत्र वर्तते पथि दूत इति अर्थद्वयस्यापि ग्रहणं वर्तते अतः अत्रापि संख्यातानुदेशः भवितुम् अर्हति इति यतो हि रोपधेतोः प्राचाम् इति रोपधात् इकारान्ताच्च प्राग्देशवाचिनः वृद्धात् वुञ् इति सूत्रार्थः वर्तते अत्र पाटलिपुत्रकः अत्र पाटलिपुत्रशब्दात् वुञ् प्रत्ययः भवति पाटलिपुत्रशब्दः रोपधः एवं काकन्दी इति शब्दः काकन्दी इति शब्दः इकारान्तः अत्र रोपधात् इकारान्तात् इत्येवं द्वौ अर्थौ तत्र स्वरूपद्वयं प्रकृतेः
अर्थद्वय पथि दूतौ इति अत्रापि संख्यात अनुदेशः स्यात्। तत्र भवस्तस्य व्याख्यानः कृतयज्ञेभ्यः इति वार्तिकमत्र दत्तम्। तो तत्र भव तस्य व्याख्यानौ इति दो अर्थद्वयम्, क्रतु शब्दः यज्ञ शब्दः अत्रापि दो, अत्रापि संख्यात अनुदेशः भवति। अर्थात् तत्र भव इति तत्र प्रत्ययः कृत्वार्थे, तस्य व्याख्यानम् इति तत्र यज्ञार्थे, एवं रूपेण अत्र संख्यातानुदेशः स्यात्। संघादिष्वयप्रभृतयः संख्यातानुदेशेन न सिद्ध्यन्ति। अत्र संघादिषु अर्थात् संघाङ्कलक्षणे श्वयिणामणि इत्यादि अत्र अत्र न स्यात्, यतोहि संघ अंक लक्षण इति त्रयः वर्तन्ते, आय यय इय, अत्र त्रयः सन्ति। त्रिषु अर्थेषु त्रिभ्यः प्रत्ययः इष्यते, त्रिष्वपि अर्थेषु, किन्तु अत्र किं स्यात्, तत्र संघशब्दात् अत्र इय प्रत्ययः, एवम् अङ्कशब्दात् अयप्रत्ययः, एवमेव तत्र लक्षणशब्दात् तत्र एवं तत्र आय यय इय इति प्रत्ययत्रयं, सङ्घशब्दात् अयप्रत्ययः, अङ्कशब्दात् यय प्रत्ययः, लक्षणशब्दात् इय प्रत्ययः, एवं रूपेण संख्यातानुदेशेन स्यात्। इष्यते सर्वेभ्यः सर्वे प्रत्ययः स्युः, अत्रापि विचारः भवति, एतस्य समाधानं नागेशभट्टः विददाति। नैष दोषः, घोषग्रहणमपि कर्तव्यम्, अर्थात् तत्र घोषग्रहणमपि भवति, सङ्घाङ्कलक्षणघोषेष्वयमणि, एवं रूपेण तत्र स्वरूपं देय, अतः अत्र दोषः न भवति, यतो हि अत्र चत्वारः उद्देश्यविशेषाः भवन्ति इति न दोषः भवति। एवं वेषो यश आदेर्भगाद् यत् खौ, तो वेषो यशाद् यश आदि इति दो, अर्थात् तत्र वेषादि यः शब्दः, यशो यशः आदि यः शब्दः, तस्मात् यत् प्रत्ययः खौ प्रत्ययः द्वौ प्रत्ययः भवता, अत्रापि संख्यातानुदेशः स्यात्। तेन वेषादिशब्दात् यत् प्रत्ययः स्यात्, यशादिशब्दात् तत्र खौ प्रत्ययः स्यात्। एवं ङसिङ्गसो ख्यात्यात् परस्य, अत्रापि दोषः, ङसिङ्गौ द्वौ ख्यात्यौ द्वौ, तत्र अत्र ङसि परे अत्र खिति शब्दयोः अत्र उकारः स्यात्, खि शब्दयोः, ङस् परे तत्र ति शब्दयोः कृतयणादेव, खिति शब्दाभ्यां खिति शब्दाभ्यां कृतयणादेशाभ्यां ङसि ङसो अकारस्य उह इति भवति, अत्र किं स्यात्, अत्र तीति शब्दाभ्यां कृतयणादेशाभ्यां अत्र उकारः स्यात्, ङसि परे ङसि ङसि ङसः ङसेः अकारस्य उह स्यात्। एवं तिति शब्दाभ्यां कृतयणादेशाभ्यां परस्य ङसः अकारस्य उकारस्य इष्यते तु उभयत्र, अतः अयं दोषः अत्रापि आपतति। एतत् समाधानं दीयते नवा समानयोगवचनात्, नवा एष दोषः, किं कारणं,
समान योग वचना समान योगे संख्यातानुदेशं वक्ष्यामि। समान योग, समान योग इत्यस्य किं तात्पर्यम्? अर्थात यत्र एकस्मिन्नेव सूत्रे तादृशं स्वरूपं वर्तते एकस्मिन्नेव, समान योगे इत्यस्य च एक योगे वक्त्रा उच्चरितानाम इत्यर्थः। एक योगे उच्चरिता नाम भिन्न योगे उच्चरिता नाम ग्रहण न भवति, अतः अत्र दोषः नास्ति। एवं रूपेण एतस्य समाधानं विदधाति। अत्र नवा समान योग वचनात् इति कथनेन न केवलं गसिगो ख्यात्यात् परस्य इत्यस्यैव समाधानम् अत्र जातम्, किन्तु येषां समाधानं पूर्वनैव विहितं वर्तते तेषामपि समाधानम् अनेन वाक्येन भगवता भाष्यकारेण कृतं वर्तते। कथम्? एतस्मिन् विषये तत्र प्रदीपग्रन्थः उद्योतग्रन्थः द्रष्टव्यः। प्रदीपकारेण किम् उक्तं वर्तते? अनुदेशः उच्चारणम् योगान्तरे तु शब्दान्तरस्य अनुमानं न तु उच्चारणमिति न्याय प्राप्त एव अयम् अर्थः। एकेन वाक्येन सर्वसमाहितं भवति अनुदेशानाम् उच्चारणम्। समानानुदेशः समानोच्चारणं तत्र भवति, अत एव संख्यातानुदेशः भवति। संख्यातानुदेशः सामान्य रूपेण तत्र उच्चारण भवति, अनुदेशानाम् उच्चारण। यदा योगान्तरे तत्र भवति सः शब्दः, तत्र तस्य उच्चारणं न भवति, अपि तु तस्य अनुमानं भवति। योगान्तरे तु शब्दान्तरस्य अनुमानं भवति, न तु उच्चारणं भवति। अतः यत्र शब्दतः उभयत्र उच्चारणं, यथा एचो यवायावः, अत्र एचः इति चत्वारः उक्ताः उद्देश्यत्वेन विधेयत्वेनापि अवायाव इति चत्वारः उक्ताः वर्तन्ते आदेशः, अतः अत्र तथा भवितुम् अर्हति। किन्तु अन्यत्र किमस्ति? तत्र समानरूपे उच्चारणं नास्ति। एतस्मिन् विषये तत्र समेषामपि समाधानं भवति। छन्दो ब्राह्मणान् इत्यत्रापि दोषः न भवति, यतो हि तत्पदोपस्थापित तस्यात् उच्चारणाभावात्। अत्र छन्दोपदेन येषां ग्रहणं भवति, ब्राह्मणपदेन यस्य ग्रहणं, तेषाम् उच्चारणं न भवति। कर्तृकर्णोश्च भूक्रियोः वेषो यशादे इत्यत्रापि तथैव, तत्र कर्तृकर्णौ इत्यत्र अन्यत्र ग्रहणं भवति, भूक्रियौ इत्यत्र अन्यत्र ग्रहणं भवति। एवं वेषो यश आदेर् अत्रापि यद्वर्तते अत्रापि तथैव दोषः। वेषो यश आदेर् भगाद् यल् अनेन अत्र केवलं यल् यत् प्रत्ययस्य कथनं वर्तते, ख प्रत्ययस्य विधानं द्वितीयेन सूत्रेण वर्तते, तत्रापि योगान्तरे कथनं वर्तते, तस्मिन्नेव योगे नास्ति। एवमेव युष्मदस्मदोश्चादेशाः एवं रूपेण तत्रापि एतस्मिन् सूत्रेऽपि भाष्ये एवं भूतः विचारः आगतः। फलतः अनेन स्पष्टं भवति यस्मिन् योगे तत्र पक्षद्वयं संसंख्याकम् उच्चरितं भवति तत्रैव एतत् सूत्रं प्रवर्तते, सर्वत्र एतस्य प्रवृत्तिर् न भवति। अर्थात् अनुमितस्य यत्र ग्रहणं तत्र प्रवृत्तिर्न भवति, साक्षात् यत्र उच्चारणं वर्तते तत्रैव एतत् सूत्रस्य प्रवृत्तिर्भवति इति स्पष्टं भवति अनेन विवेचनेन। तत्रापि अपरः विचारः भवति, यथा संख्यानु तत्र यत् ग्रहणं वर्तते तस्मिन् विषये तत्र दोषः, तस्य दोषः विदो लटो वा
इति भाष्यकार कथे तस्य एतस्य लक्षणस्य दोषः विदो लटो वा इति संख्यातानुदेशः न प्राप्नोति शब्दतः इति कदम हेतु यत्र लटः विदः लटो वा इत्युक्तं वर्तते अत्र लटः स्थाने विदधातोः येषां ललादीनां विधानं वर्तते तेषां साक्षात् कथनं नास्ति तेषां अनुवृत्तिर्भवति परस्मैपदानां लमाः इत्यत्र तत्र एतेषां लथुस् इत्यादीनां अत्र अनुवृत्तिर्भवति तर्हि अनुवृत्ते सत्त्वात् अत्र अनुमानमेव न तु साक्षात् उच्चारणम् अतः अत्रापि संख्यातानुदेशः न भविष्यति एवं धमाधेटोः नाडी मुट्योश्च धमाधेटो नाडी मुट्योश्च संख्यातानुदेशो न प्राप्नोति अत्र धमाधेटो नाडी मुट्योश्च अत्रापि संख्यातानुदेशः न प्राप्नोति यद्यपि अत्र धमाधातुः धेधातु इति धातुद्वयं नाडी इत्यर्थः मुष्टि इत्यर्थः इति द्वयम् अत्र संख्यानुदेशः भवितुम् अर्हति अत्रापि अत्र परन्तु भाष्यकारेण अत्र तथा दत्तम् एतस्मिन् विषये उद्योतकारः कथयति इदं तृतीयाध्यायस्थभाष्यविरोधात् एकदेशिवचनं वर्तते अर्थात् एतद् यत् कथनं वर्तते तद् स्तने धेटः मुष्टध्मश्च धेटश्च एवं रूपेण स्तने धेटः स्तनन्धयः मुष्टध्मश्च धेटश्च मुष्टिन्धयः एवं रूपेण तत्र समाहितं वर्तते स्तने धेट् इत्यत्र इत्येव तत्र तथा दोषः भवति एवं नासिका नाडी मुष्टि घटी खारिष्यति वाच्यम् इति वार्तिकेन नासिकन्धमः नासिकन्धयः नाडिन्धमः नाडिन्धयः मुष्टिन्धमः मुष्टिन्धयः एवं रूपेण तथा व्याख्यानस्य धेट् इति सूत्रे विहितं वर्तते अतः एतत् सूत्रं तत्र एतत् वार्तिकम् एकदेशविरोधकथनं वर्तते फलतः एतस्य विषये अत्र प्रत्याख्यानं विहितं नागेशभट्टेन एतस्य खलगोरथा नीत्रकट्यचश्च अत्रापि तत्र दोषः खलगोरथ खलगोः अथादि नीत्रकट्यचश्च संख्यानुदेशेन तेषां न प्राप्नोति एवं सिन्धोपकाराभ्यां कन अणयौ सिन्धुशब्दात् अपकारशब्दात् कन प्रत्ययः अणश् प्रत्ययः सिन्धोभ्यापकाराभ्यां कन अणयौ च कन् प्रत्ययो भवति अण अय प्रत्ययो भवति अत्रापि संख्यातानुदेशः न स्यात् यतोहि अत्र प्रत्ययत्रयस्य कथनं वर्तते युष्मदस्मदोश्चादेशाः युष्मदोश्च आदेशाः संख्यातानुदेशान् न सिद्ध्यन्ति वां तत्र बहुवचनस्य वस्नसौ इत्यादिषु योगेषु अनुमीयमानत्वात् तेषाम् अनुमानं भवति अतःत्रापि दोषः वर्तते तस्मात् किं ग्राह्यम् भाष्यकारः एतस्मिन् विषये पृच्छति तस्मात् यस्मिन् पक्षे अल्पांशीयाः दोष अल्पीयांशः दोषाः तम् आस्थाय प्रतिविधेयं दोषेषु भाष्यकारः सम्यक् समाधाति सः कथयति यस्मिन् पक्षे दोषाः न्यूनाः वर्तन्ते तम् आस्थाय कार्यं करणीयं ये च दोषाः आगच्छन्ति तेषां समाधानं विधेयम् इति एतस्य तात्पर्यं वर्तते अत्र कीदृशः विचारः कीदृशः तत्र कीदृशं समाधानम् एतस्मिन् विषये अपेक्षितं वर्तते
कथम समाधानम भवतु अर्हति एतत् विषये वयम् श्वः तत्र चिन्तनं कर्ता स्मः अधुना अद्यैव विरम्यते अत्रैव विरम्यते सर्वेभ्यो नमः जयतु भारतं जयतु संस्कृतम्।